उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद् भारतं नाम भारती यत्र सम्पति। अहं भारतं गंगा यमुनेत्यादिभिः पवित्रनदीभिः नगराज हिमालयेत्यादिभिः पर्वतैः रमणीयैः पवित्रैश्च तीर्थक्षेत्रैः समृद्धा भूः। मदाश्रिताः अनेकाः संस्कृतयः मुस्लिं क्रैस्त जैन बौद्धेत्यादि मतानि नाना संप्रदायाश्च। प्रत्येकं जनपदः उच्छ्राय स्थितेः अधः पतनस्य च साक्षी अहम्। मम स्वत्वस्य विनाशाय बहुधा प्रयत्नाः अजायन्त, परं साफल्यं केनापि नाप्तम्। संस्कृतं संस्कृतिः एव मम मूलम्। राम कृष्ण सावित्री गार्गीत्यादि पुण्यव्यक्तीनां जननी अहम्। अतएव सहस्रशः वर्षेभ्यः स्वर्णचटकेत्यादिभिः नामभिः जनाः मां सम्पूजयन्ति।